हनूमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्ठः फल्गुणः सकः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीता सन्देशहारकः। लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् न भयम् विद्यते तस्य सर्वत्र विजयी भवेत्। स्वस्ति श्री हनुमद्वादशनामस्तोत्रम् सम्पूर्णम्। हनूमानञ्जनासूनुः वायुपुत्रो महाबलः। रामेष्ठः फल्गुणः सकः पिङ्गाक्षोमितविक्रमः।